हरि ओम नमो नमः। एताः अश्वाः सन्ति, एताः लिल्ली घोड़ी इति नामना वयं जानीमः। एताः वर्षाकाले अत्यधिकं दृश्यन्ते, एताः पूर्वं क्षेत्रेषु भवन्ति स्म, परन्तु अधुना जनाः क्षेत्रं न गच्छन्ति, अतः एताः एव गृहं आगच्छन्ति। लिल्ली घोड़ी एकः वर्षाकृमिः एव भवति। एताः यत्रापि दृश्यन्ते तत्र एतासां संख्या अत्यधिका भवति। एताः सर्वत्रैव समूहे एव भ्रमन्ति। अस्याः संस्कृतनाम किं भवति एतत् अहं न जानामि, परन्तु किञ्चित् किञ्चित् स्मरणं भवति। एकवारं अन्वेषणं कृतवान् आसम्, तदा अस्य नाम शतपदी एवं किंचित आसीत्। संभवतः अस्याः शतं पादाः भवन्ति। एताः दृष्ट्वा तु ज्ञायते यत् अस्याः शतं पादाः भवन्ति, परन्तु गणनां कृत्वा ज्ञातुं शक्यते। जय श्री राम, वंदे मातरम।